ललिता सहस्रनाम स्तोत्रम् ध्यानम् अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानी। करकलितलसद्देम पद्मांबराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षु कोदण्डा पञ्चतन्मात्रसायका निजा सौगन्धिकलशत्कच कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाहचलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्ति तिरस्कारिणा साभरणभासुरा कदम्बमञ्जरी क्लुप्तकन्नपूरमनोहरा ताटङ्कयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्री न्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीतिकामोद समाकर्षद्दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्जित कच्छपि मन्दस्मित प्रभापूरमज्जत्। Thank you.
महागौरीमूर्तये नमः दुर्भजां त्रिनेत्रां च कालकण्ठीं च कर्णिकां दुष्ट्राग्रालोदनां व्याघ्रजन्माम्बरां वरदां केटकं शूलहस्तं च कपालं कमलं तथा किङ्किणीमालया युक्तां भजेत् कालीं वरप्रदाम् ॐ श्री महाकाल्यै नमः ॐ श्रीं काल्यै नमः ॐ श्रीं कराल्यै नमः ॐ श्रीं कङ्काल्यै नमः ॐ ह्रीं कङ्कालरसनामृतायै नमः ॐ ह्रीं कपालधारिण्यै नमः ॐ ह्रीं कल्याण्यै नमः ॐ ह्रीं करवीरप्रियायै नमः ॐ ह्रीं नीलालकायै नमः ॐ ह्रीं नीलिन्यै नमः ॐ ह्रीं नीलाञ्जनसमप्रभायै नमः ॐ ह्रीं मांसनायै नमः ॐ ह्रीं दीर्घयुक्तायै नमः ॐ ह्रीं तारकण्यै नमः ॐ ह्रीं ज्वलन्नेत्रे नमः ॐ ह्रीं रक्तवाण्यै नमः ॐ ह्रीं कण्ठिन्यै नमः ॐ ह्रीं योगिन्यै नमः ॐ ह्रीं मातङ्गी नमः ॐ ह्रीं ढागिन्यै नमः ॐ ह्रीं खागिन्यै नमः ॐ ह्रीं कालरात्रिकायै नमः ॐ ह्रीं मालिन्यै नमः ॐ ह्रीं मातृका सेव्यायै नमः ॐ ह्रीं भूतवेदार्थसम्प्रदायै नमः ॐ ह्रीं मनोन्मन्यै नमः ॐ ह्रीं महागौर्यै नमः ॐ ह्रीं महारौद्रे नमः ॐ ह्रीं महाध्वन्यै नमः ॐ ह्रीं दीप्तज्वालामुखी नमः ॐ ह्रीं बालायै नमः ॐ ह्रीं मायायै नमः ॐ ह्रीं त्रिपुरसुन्दर्यै नमः ॐ ह्रीं फाणासनायै नमः ह्रीं फलविकरण्यै नमः ह्रीं फलप्रबधन्यै नमः ह्रीं सर्वभूततमन्यै नमः ॐ श्री मनोन्मन्यै नमः ॐ श्री महादुर्धायै नमः ह्रीं मणिमास्तये नमः ह्रीं महिमास्तये नमः ह्रीं गरिमास्तये नमः ह्रीं लघिमास्तये नमः ह्रीं प्राप्तिसिद्धये नमः ह्रीमीषित्वसिद्धये नमः ह्रीं वशित्वसिद्धये नमः ॐ श्री महादेव्ये नमः नामार्चनपूजां समर्पयामि।